श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञार्थमनयः सर्वे परां सिद्धिमिदो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः मम योनिर्महद् ब्रह्म तस्मिन् गर्भं ददाम्यहम् सर्वयोनिषु कौन्तेया मूर्तयः सम्भवन्ति याः सत्त्वं रजस्तमैति गुणा प्रकृतिसम्भवाः सुखसंज्ञेन बध्नाति ज्ञानसंज्ञेन चानका व्रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् परिबध्नाति कौन्तेया कर्मसंज्ञेन देहिनम् ब्रह्मसज्ञानसं विद्धि मोहनं सर्वदेहिनाम् प्रभवति भारत सत्त्वं सुखे सञ्जयति रज कर्मणि भारत सत्त्वं भवति भारत रजस्सत्त्वं नमश्चैव तमस्सत्त्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाशमुपजायते ज्ञानं यदा तदा विद्याद्विवृत्तं सत्त्वमित्युदा लोभः प्रवृत्तिरारम्भः कर्मणाम समस्पृहा रजसे कानि जायन्ते विवृत्ते वरदर्शव अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तानि जायन्ते विवृत्ते कुरु नन्दन यदा सत्त्वे प्रबुद्धे तु प्रलयं याति देहमृतो ततोत्तमविनां लोकान् अमलां प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रवीणस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः ज्ञानमेव च दुर्गं गच्छन्ति सत्त्वसाः मध्ये तिष्ठन्ति राजसाः गुणेभ्यः कर्तारं यदा दर्शानुपश्यति गुणेभ्यश्च परं वेति मद्भावं शोधि गच्छति देहसमुद्भवान् जन्ममृत्युचरा दुःखैः अर्जुन उवाच कैलिङ्गै स्त्रीन् गुणानेतान् अतीतो भवति प्रभो कथं चैतान् गुणानपि वर्तते भगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव संप्रवृत्तानि न निवृत्तानि काङ्क्षते उदासीनपदासीनः गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति मेङ्गते समदुःखसुख स्वस्थः समदोषास्म काञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्म संस्तुतिः मानावमानयोस्तुल्यः तुल्यो मित्रारि पक्षयोः परित्यागी गुणातीतः स उच्यते वाञ्छयो व्यभिचारेण भक्तियोगेन सेवते सगुणां समतीर्यैतान् ब्रह्मभूयाय कल्पते ब्राह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः हरिः ओम् हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम
Krishna.